श्रीप्रज्ञावर्धनस्तोत्रम् ॐ अस्य श्रीप्रज्ञावर्धनस्तोत्रमन्त्रस्य सनत्कुमारऋषिः स्वामी कार्तिकेयो देवता अनुष्टुपछन्दः मम सकलविद्यासिद्ध्यर्थं जपे विनियोगः श्रीस्कन्द उवाच योगीश्वरो महासेन कार्तिकेयोऽग्निनन्दनः सनत्कुमारसेनानी स्वामिशङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखि त्वचः तारकारेणुमापुत्र क्रौञ्चारातिषडानना शब्दब्रह्मस्वरूपश्च सिद्धसारस्वतो गुरुः सनत्कुमारो भगवान् भोगमोक्षप्रदप्रभो शरजन्मागणाधीशो पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शना अष्टाविंशतिनामानि मदीयानीति अपठेत् श्रद्धया युक्तो को वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या इति श्रीरुद्रयामलरहस्ये प्रज्ञावर्धनस्तोत्रं सम्पूर्णम्